हरिः ओम शन्नो देवीरभिष्टय आपो भवन्तु पीतये संजोराभिस्रवन्तु नः नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्चरम् गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ध्यानामि अक्षदां समर्पयामि अथ चन्दनं श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यतां चन्दनं समर्पयामि चन्दनस्योपरि अक्षदाम् अर्पयेत् अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्ता सुशोभिताः मया निवेदिता भक्त्या गृहाण परमेश्वर चन्दनस्योपरि अक्षदाम् अर्पयामि सकल नाना परिमल सौभाग्य मंगल द्रव्यम् अर्पयेत् अहिरिव भोगैः प्रजेते बाहुञ्जाय हेतिं परिबाधुमानः हस्तगुणो विश्वाभ्ययुनान् विद्वान् पुमां पुमागो सम्परिपा तु विश्वतः सौभाग्यद्रव्यम् अर्पयामि अथ पुष्पम् अर्पयेत् माल्यादीनि सुगन्धेनि मालत्यादीनि वै प्रभो मया रथानि पूजार्थं पुष्पाणि प्रतिगृह्यताम् ऋतुकालोद्भव प्राप्त पुष्पम् अर्पयामि सद्गुरु साईनाथ देवताभ्यो नमः महानैवेद्यं निवेदयामि।